ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 20 श्लोका 6। जितेन्द्रदत्तां कमनीं जयन्तीं जितेन्द्रदत्तां कमनीं जयन्तीं अथ अथोद्वहन् आत्मरत आशयः अपि आत्मरताशयोऽपि अथोद्वहन्नात्मरताशयोऽपि जितेन्द्रदत्तां कमनीं जयन्तीं अथोद्वहन्नात्मरताशयोऽपि अजीजनः तत्र शतं तनूजान् येषां क्षितीशः भरतः भरतोऽग्रजन्मा येषां क्षितीशो भरतोऽग्रजन्मा अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा जितेन्द्रदत्तां कमनीं जयन्तीं अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा जितेन्द्रदत्तां कमनीं जयन्तीं अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा जितेन्द्रदत्तां कमनीं जयन्तीं अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा जितेन्द्रदत्तां कमनीं जयन्तीं अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा।